हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचिता महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्यमध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानमस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి. వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. సమావర్తో అనివృత్తాత్మా దుర్జయో దురతిక్రమః దుర్లభో దుర్గమో దుర్గో దురావాసో దురారిహ. సమావర్తః సమానం ఆవర్తనం ఇత్యుక్తే సంసార చక్రం సర్వం సమ్యక్ ప్రవర్తయతి అథవా చాలయతి. ఓకే, ఆవర్తనం ఇత్యుక్తే తత్ర చలనం. ఓకే, అత్ర అనంతరం శ్లోకే సమావర్తః అత్ర అనివృత్తాత్మా వా నివృత్తాత్మా వా కథమపి స్వీకరోతు, అత్ర అర్థద్వయమపి అస్తి. అత్ర నివృత్తాత్మా ఓకే ఇత్యుక్తే తత్తః నిర్గతః ఆత్మ. కుతః నిర్గతః ఇత్యుక్తే తత్ర సంసార విషయేషు వినా భగవద్ విషయేషు పరివర్తిత ఆత్మ. నివృత్తః ఇత్యుక్తే సంసార విషయేషు నివృత్తః ఆత్మ. ఓకే, అనివృత్తాత్మ ఇత్యుక్తే చలనం వినా ఏకత్ర ఏవ సర్వత్ర వ్యాప్తః ఆత్మ. స్పష్టం వా? కథమపి స్వీకరోతు ఇతి. తత్ర అకారः अस्ति चेत् एकः अर्थः, अकारः नास्ति चेत् अपरः अर्थः. ओके, तत्र अनिवृत्तात्मा इत्युक्ते सर्वव्यापी, स्थिरतया एकत्रैव तिष्ठति किन्तु सर्वत्र व्याप्तः भवति, न चलति किन्तु तत्र व्याप्तः अस्ति. ओके, सः निवृत्तः इत्युक्ते संसार विषयेभ्यः निवृत्तः. ओके, परिवर्तितः. ओके इति. दुर्जयः एतं पराजयं कर्तुं कोऽपि न शक्नोति. ओके ओके, एतस्य उपरि कोऽपि अथवा जयं प्राप्तुं कोऽपि न शक्नोति, नो चेत् एतस्य उपरि जयं प्राप्तुं कोऽपि न शक्नोति. दुरतिक्रमः एतस्य अतिक्रमणमपि दुर्लभम् इत्युक्ते वस्तुतः असाध्यम् इति, कष्टम्. एतस्य अतिक्रमणम् अपि इति. किन्तु अत्र वदति भयादस्याग्निः तपति भयात् तपति सूर्यः भयात् इन्द्रश्च वायुश्च मृत्युर्धावति पंचमः
इति कठोपनिषत् अस्ति इति। इत्युक्ते एतम् अतिक्रम्य कोऽपि न गच्छति इत्युक्ते सर्वमपि एतस्य अधीने एव भवति। एतस्मात् भीत्या सर्वे कार्यं कुर्वन्ति। एकमेकं किं वदति, सर्वे कार्यं कुर्वन्ति इत्युक्ते एतस्य उपरि एतस्मात् भीत्या अग्निः दाहनकार्यं करोति, ज्वालनकार्यं करोति, सूर्यः प्रकाशनकार्यं करोति, इन्द्रः तत्र इतरदेवेभ्यः वृष्टिः वर्षकार्यं करोति, वर्षणकार्यं करोति। अनन्तरं यमः अपि तस्य कार्यं कर्तुं सः भीत्या धावति। कस्मात् भीतिः? विष्णोः सकाशात् भीतिः। विष्णुः इत्युक्ते भीतिः। एतस्य प्रमाणमस्ति कठोपनिषत् वाक्यम्। ओके, भयात् अस्य अग्निः तपति, भयात् तपति सूर्यः, भयात् इन्द्रश्च वायुश्च, वायुः अपि अहं विस्मृतवती, इन्द्रश्च वायुश्च मृत्युः च धावति पञ्चमः। इत्युक्ते एतेपि विष्णोः नाम्ना। ओके, भीत्या विष्णुः इत्युक्ते भीत्या एते कार्यं कुर्वन्ति। स्पष्टं वा? इति एतस्य दुरतिक्रमः, एतम् अतिक्रम्य कर्तुं न शक्नुवन्ति इति। ओके, दुर्लभः इत्युक्ते वस्तुतः वयं यदि यत् पृच्छामः भगवान् ददाति इति अस्माकं भगवतः उपरि यदि विश्वासः अस्ति इत्युक्ते तस्य कारणं बहु जन्मेभ्यः अस्माकं संस्कारः, बहु जन्मेभ्यः वयं तस्य भक्ताः स्मः। अतः अस्मिन् जन्मनि भगवतः उपरि अस्माकं विश्वासः अस्ति। स्पष्टं? भगवान् अहं भगवन्तं प्रार्थयामि, सर्वे पश्यति, वयं वदामः प्रार्थयामः तर्हि लभ्यते इति वयं वदामः, किन्तु सर्वे न अङ्गीकुर्वन्ति। किमर्थं ददाति इति वदन्ति। भगवान् इति किमपि नास्ति, तथा सः किमपि न ददाति इति वदति। इत्युक्ते अस्माकं बहु जन्मेभ्यः भगवता सह कश्चन सम्पर्कः अस्ति। अतः अत्र पश्यतु, अतः अस्मिन् दुर्लभः इति शब्दस्य दुर्लभेन भक्त्या एषः लभ्यः। ओके, अत्यन्तं दुर्लभम् एतस्य प्रसादम्, अनुग्रहण प्राप्तिः बहु दुर्लभम्। ओके, एतस्य वदन्ति जन्मान्तर सहस्रेषु तपो ज्ञान समाधिभिः नराणां क्षीणपापानां कृष्णेः भक्तिः प्रजायते इति व्यासस्य वचनम् इति वदन्ति। वाक्यम् अवगतवन्तः किल? जन्मान्तर सहस्रेषु, ओके, तपो ज्ञान समाधिभिः, ओके, एतानि सर्वाणि कार्याणि यदि कुर्मः, यदि जनाः कुर्वन्ति, तदा किं भवति? नराणां पापः क्षीणः भवति, तथा कृष्णे भक्तिः भवति इति। किन्तु पापः पुण्यम् इति किमपि नास्ति। तथा प्रतिजन्मनि अस्माकं तस्य उपरि तत्र यदि विश्वासः भवति, प्रतिजन्मनः विश्वासः वर्धते। अतः इतोपि सामीप्यम् अधिकं भवति भगवता सह। ओके, अत्र पापः नश्यति इति तु तथा पापं पुण्यम् इति किमपि अस्ति इति वयं न विश्वसिमः। ओके, तत्र तथा किमपि नास्ति। इदानीम् अद्य वस्तुतः अहं बहुवारं वदामि, विष्णुसहस्रनामस्तोत्रं शृणुमः इति कश्चन विचारः आगतः इत्युक्ते एतत् केवलम् अद्यतनविचारः, एतत् केवलम् अस्य जन्मस्य विचारः। म्यूट्లోకి వెళ్ళారు అనుకుంటారా? न श्रूयते? श्रूयते? किमभवत्? श्रूयते किल?
किन्तु एतद् अल्पमस्ति, किञ्चित् वरं चार्ट् पायिण्ट् स्थापयतु एकक्षणं। न श्रूयते वा उषायाः? నా శ్రూయతే మధ్య మధ్యలో కట్ అయిపోతుంది నాకు. ब्रेका ఇప్పుడే ఇప్పుడే एकवारम् एतस्य वस्तुतः एतत् नास्ति। एतदपि जन्म जन्मान्तर सुकृतमिति वदामि, भवती न श्रूयते इति वदति। నా నెట్వర్క్ ప్రాబ్లమో మీది ప్రాబ్లమో? అన్యా శ్రోతం శక్యతే వా? అంటే జన్మ జన్మల పుణ్యం వాళ్ళకే ఉందేమో అన్య, నాకు లేదేమో. వాళ్ళిద్దరికే ఉన్నట్టుంది, నాకు లేదా ఏంటి బాబు? నెక్స్ట్ మోక్షం అవసరం లేదా లేకపోతే లేదంటావా? ఏమిటంటావు? నెక్స్ట్ మోక్షం మమాపి యతస్మిన్ చార్జ్ అవ్వవచ్చు. నేను చార్జ్ పెట్టుకుని ఒక్కసారి మళ్ళీ అంటే చార్జ్ పెట్టుకుని వింటాను. చార్జ్ అయిపోతుంది. అహం తు అనువర్తయామి. ఓకే, एतत् दुर्लभः इति शब्दस्य अर्थं ज्ञातवन्तः किल? दुर्लभेन, ओके, अथवा दुर्लभया भक्त्या एषः लभ्यः। अत्यन्त भक्तिः यदि भवति सः एव एतं प्राप्तुं शक्नोति। अतः इत्युक्ते किमपि नास्ति, ज्ञानं प्रतिजन्मनि एतेन सह अस्माकं सम्पर्कः अस्ति इति कारणात् अस्मिन् जन्मनि वयम् इतोपि किञ्चित् अग्रे तं ज्ञातुं प्रयत्नं कुर्वन्तः स्मः इति। दुर्गमः इत्युक्ते एतं ज्ञातुं प्रयत्नं कुर्मः चेत् अपि न सुलभं। सुलभतया एतम् अवगन्तुं न शक्नुमः। ओके, अवगमनेन दुर्लभम् इत्युक्ते कष्टम् इति। दुर्लभम् इति शब्दस्य किमपि कष्टम् इति वयं कठिनम् इति स्वीकर्तुं शक्नुमः। ओके, दुर्गमः इत्युक्ते अत्यन्त कष्टेन एतम् अवगन्तुं शक्नुमः। ओके, दुर्गः इत्युक्ते यदि कार्यं कुर्मः तर्हि विघ्नाः इति वा कुत्रापि बाधा भवति चेदपि एतस्य समीपे एव ये भवन्ति, ओके, तान् रक्षति। मम कष्टम् अभवत्, मम किमपि काठिन्यम् अस्ति, मम एषा बाधां कल्पयति इति भगवतः सकाशात् दूरं गच्छति चेत् सः किमपि न करोति। तस्मिन् कठिनपरिस्थितौ अपि यदि तेन सह तिष्ठति तर्हि तं रक्षति इति दुर्गः इति शब्दस्य अर्थः। ओके, बाधेभ्यः यः बहिः आगच्छति तस्य कृते एषः सुलभः। दूरवासः इत्युक्ते अत्यन्त कठिनप्रयत्नेन ये एतस्य कृते प्रार्थयन्ति तेषां हृदयेषु निवसति। एषः अस्माकं हृदये तिष्ठतु, अस्माकं गृहे तिष्ठतु इत्युक्ते सामान्यतः बहुप्रयत्नः करणीयः। कठिनप्रयत्नेन सः हृदयेषु वासं करोति। दुरावासः इत्युक्ते अत्यन्त कष्टेन, ओके, हृदयेषु
हृदये निवसति निवासयति स्वयं निवसति अथवा तं भक्तं तस्य हृदये स्थापयति ओके तस्य निमित्तं बहु तत्र कठिनता भवति चेदपि प्रार्थनीयम् दुरारिह एतस्य अर्थं भवन्तः वदन्तु दूरा अरिह हा इत्युक्ते मारयति इति अरि इत्युक्ते శత్రుః చెడు శత్రువులను హరించేవాడు దుష్టాన్ శత్రూన్ నాశయతి దానవాన్ దానవాः इत्युक्ते राक्षसाः दानवान् नाशयति वक्तुं प्रयत्नं करोति वा प्रसाद् आम् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह समावर्तः सर्वं समानेन पश्यति लोकं सर्वं समानेन चालयति इति निवृत्तात्मा यस्य आत्मा संसार विषयेषु निवृत्ता इति संसार विषयेभ्यः निवृत्तः फ्रम् मेटीरियल् आस्पेक्ट् संसार विषयेभ्यः पञ्चमी विभक्ति अथवा तद् वस्तुतः पञ्चमी विभक्ति विषयेभ्यः फ्रम् मेटीरियल् निवृत्ता दुर्जयः तं जयितुं न शक्यते दुरतिक्रमः केऽपि अतिक्रमणं कर्तुं न शक्नुवन्ति दुर्लभ बहु काठिन्येन सह लभ्यते कठिनं तपस्सु करोति चेदेव लभ्यते दुर्गमो तं प्राप्तुं मार्गं बहु कठिनं भवति इति दुर्गो दुर्गः यः कष्टसमये अपि तं पूजयति तं दुर्गः इव रक्षति सः रक्षति अतः तस्यैव दुर्गः इति अर्थः ओके तस्य क्रिया एव दुर्गः इति शब्दस्य सः अर्थः खलु अत्र पूजां करोति इति वा अथवा स्मरति इति वा कष्टकालेपि यदि स्मरति तर्हि रक्षति अतः सः दुर्गः दुर आवासः तं यदि हृदये भक्ताः स्थापयितुम् इच्छति तद् बहु कठिनं यदि विष्णुः भक्तानां स्थापनीयं तर्हि अपि तदपि कठिनम् अत्यन्त कठिनेन स्वहृदये स्थापयति अथवा सः आगत्य भक्तस्य हृदये तिष्ठति तत् किञ्चित् कष्टम् इति कठिनम् इति अर्थः तावत् दुरारिह दुष्टानां दुष्टशत्रूणां नाशयति इति सत्यं दुष्टशत्रूणां नाशकः अन्यदेकं श्लोकं वदामि वा शुभाङ्गो लोकसारङ्गः सुतन्तु सुवर्धनः किल शुभाङ्गः लोकसारङ्गः सुतन्तुः यस् सुतन्तुः अनन्तरं तन्तुवर्धनः विसर्गः गच्छति किल तन्तुः एकः शब्दः सुतन्तुः नो सुतन्तु तत्र विसर्गः सुतन्तुः ओके यदि विसर्गम् अत्र स्वीकुर्मः तर्हि तत्र केवलं ता एव तिष्ठति किल अतः तन्तुवर्धनः इति शुभाङ्गो लोकसारङ्गः
सुतन्तुः तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभाङ्गः शुभाङ्गः इति शब्दस्य अर्थः कः अरविन्द शुभ अङ्गः वदन्तु केपि सम्यक् మంచి శుభకరమైన శరీరం शरीरं శరీరం तावत् मङ्गलकर अवयवानि एतस्य सन्ति इति ओके शुभकर अवयवानि सन्ति इति ओके लोकसारङ्गः इत्युक्ते ओङ्कारस्वरूपः सारङ्गः इत्युक्ते चालयति म्यूजिक् लोकं चालयति इति चिन्तयतु लोकस्य चालकः इति सः अपि अर्थः अस्ति किन्तु ओङ्कारस्वरूपः इति अपि अर्थः अस्ति लोकस्य तत्र लोकसागरं गृह्णाति इति अपि एक अत्र बहवः अर्थाः वदन्ति अपि च अन्यदपि वदति एतत् कश्चन एतदस्ति किल पुष्पेभ्यः मधु स्वीकरोति किं तत् भ्रमरं वा तदेव तत्र भ्रमरः एव तेलुगु भाषायां तुम्यदा वा तस्य सः यथा पुष्पेभ्यः मधुरं स्वीकरोति तथा एषः लोकस्य सर्वस्यापि ओके रसम् आस्वादयति ओके लोकस्य रसम् इत्युक्ते किम् इत्युक्ते निर्वहणं सर्वं पश्यति इत्येव अतः एषः लोकसारः नाम प्रणवः इति एकमर्थं शङ्कराचार्यैः दत्तं लोकसागरः इत्युक्ते प्रणवः इत्युक्ते प्रणवम् इत्युक्ते ओङ्कारः ओके ओङ्कारस्वरूपः इति एकः अर्थः सुतन्तुः तन्तुवर्धनः यत्र पश्यतु वस्तुतः वयं जानीमः तन्तुः इति शब्दस्य किञ्चित् सूत्रम् इति किल ओके तन्तुवायः इत्युक्ते एतत् खादी वस्त्रं ये नयन्ति तत्र तान् तन्तुवायः इति वदन्ति बटन् नेचे वाळनि तन्तु तत्र सूत्रं दारम् इति ओके अत्र सुतन्तुः इत्युक्ते समीचीनं विस्तीर्णम् अस्ति विस्तीर्णम् इत्युक्ते सर्वं लोकम् एकं सूत्रम् इव एतस्य लिङ्क् भवति भगवान् लोकेन सह एकं तन्तु सुतन्तुं स्थापयति तन्तु इत्युक्ते कार्यम् इति न वा नास्ति कार्यम् इति अर्थम् अत्र नास्ति तन्तुः इत्युक्ते अत्र तु विस्तीर्णम् इति अर्थं दत्तवन्तः विस्तीर्णम् इति शब्दस्य किञ्चित् सर्वव्याप्तम् इति अर्थः ओके सुतन्तुः तन्तुः इत्युक्ते कार्यम् इति कुत्र आगतम् తంతు అంటే మనం తంతు అంటాం కదా तेलुगु तद् नास्ति किल तन्तुवायः इत्यपि वयमेकं संस्कृतपदं पूर्वं पठितवन्तः तन्तुवायः इत्यादिकम् इत्युक्ते ये वस्त्राणि तत्र किम् आङ्ग्लभाषायां वीविङ्ग् वा किमपि वदन्ति किल नेयडं तत् किमपि ओके तन्तु इत्युक्ते ओके तत् कार्यं न तत् वस्तु ओके तन्तु इति तत् तन्तु तलम्बरालु सर्वमपि तेलुगु पदं स्यात् संस्कृते नास्ति तन्तुः इति ओके सुविस्तीर्णः अपि च अन्यदपि पश्यतु विशेषार्थः अस्ति तन्तुवर्धनः तन्तुवर्धनः इत्युक्ते किं वर्धनम् इत्युक्ते किम् अत्र उत्तमम् अस्ति एतस्य अर्थं परिशीलयन्तु वर्धनम् इत्युक्ते किं प्रोग्रेस् प्रास्परिटी इति अभिवृद्धिः इति चिन्तयामः इत्युक्ते मैक्सिमम् अभिवृद्धिं प्राप्य पुनः यदि प्रणवं यदि अन्यस्मिन् जन्मनि यदि गमनं भवति तदपि अभिवृद्धिः एव अतः भगवान् अत्र वर्धयति लयमपि करोति द्वयमपि अस्ति तन्तुवर्धनः इति शब्दस्य
एतत् लिङ्क् यदस्ति एतत् सूत्रं यदस्ति ओके एतस्य लोकस्य यत् सूत्रम् अस्ति एतत् सूत्रं वर्धयति अपि च एतस्य सूत्रस्य लयमपि करोति लयमपि वर्धनमेव इत्युक्ते वयम् इंटर्मीडियेट् कालेज् त्यक्त्वा अन्यत्र गच्छामः अत्र त्यक्तवन्तः ओके लयम् अभवत् तर्हि अग्रे गतवन्तः तद् अभिवृद्धिः एव किल अत्र त्यक्तम् इति कारणात् एतत् किमपि नष्टम् इति नास्ति किल अतः अभिवृद्धिवर्धनम् इति शब्दस्य तत्र अभिवृद्धिः लयः अपि वर्धनमेव इति अत्र दर्शयन्ति शङ्कराचार्याः ओके वर्धः इति शब्दस्य ఏం రాయాలి దీన్ని तदेव वदामि वर्धः इति शब्दस्य अर्थः ओके अभिवर्धनं लयकरणम् इति ओके द्वयमपि अस्ति भवन्तः किं लिखन्ति इत्युक्ते प्रपञ्चं वर्धयति प्रपञ्चम् अभिवर्धयति इति लिखति किन्तु मनसि अस्माकम् आलोचना भवतु लयकरणमपि अभिवृद्धिः एव ओके लयकार्यमपि एषः करोति इति मनसि स्थापयति ओके सुतन्तु पुनः एकवारं वदतु एक सुतन्तु सुतन्तु हा सुतन्तुः इत्युक्ते लोकेन सह एकं समीचीनं सूत्रं रक्षति व्यापयति ओके एकं समीचीनं सूत्रम् ओके अथवा लिङ्क् इति प्रायः यदि आङ्ग्लभाषा अस्माकं व्यवहारभाषामिति वदामः लोकेन सह ओके सम्यक् सूत्रं तन्तुं स्थापयति सूत्रं रक्षति ओके इत्युक्ते एतस्य लोकस्य लोकेन सह कश्चन सम्बन्धः अस्ति इति विशेषसम्बन्धः अस्ति तस्य रक्षणसम्बन्धः अस्ति इति अनन्तरमस्ति तदेव तन्तु वर्धयति यत् रक्षयति रक्षणमेव अभिवृद्धिम् अपि सः एव ददाति अस्माकं प्रोग्रेस् अपि भगवान् एव ओके एतत् प्रोग्रेस् एव अग्रे यदि एतस्य यदि सृष्टिः एतत् सर्वं तत्र विश्वं सर्वमपि सृष्टिं कृत्वा अनन्तरं यदि लयं करोति तत् लयः अपि अभिवर्धने एव वृद्धौ एव कश्चन कार्यं लयकार्यं किमपि नाशनकार्यम् इति तत् किमपि तत्र लघुकार्यम् इति न चिन्तनीयं लयः अपि इदानीं पश्यतु कार्यं कुर्वन्ति ओके यदा 60 वर्षाणि भवति रिटैर् भवति तत् किम् अभवत् तत् किमपि त्यक्तवन्तः वा तदपि अभिवृद्धिः एव किल अन्यथा जीवनम् अतः अत्र तन्तुवर्धनः इति शब्दे वर्धनशब्दस्य ओके वर्धनं तस्य लयकरणं द्वयमपि भगवान् करोति इति अर्थः किन्तु केवलं यदि भवन्तः पदस्य एकमेव अर्थं लिखितुं यदि इच्छन्ति तर्हि लोकस्य विस्तीर्णं वर्धयति इति लेखन्तु तावदेव ओके ప్రపంచం యొక్క విస్తీర్ణాన్ని పెంచువాడు ఓకే పెంపొందించువాడు ఇది అత్ర अस्ति ओके अथवा प्रलयम् इति किमपि अर्थं लिखति इन्द्रकर्म इत्युक्ते इन्द्रः यदा देवतानाम् उपरि तत्र प्रभुत्वं कुर्वन् सर्वेपि यदा स्वस्वकार्येषु कार्यं कुर्वन्ति वा न वा इति निर्वहणं करोति तथा एषः अपि भगवान् विष्णुः अपि लोके सर्वत्र अपि सर्वं सम्यक् प्रचलति वा न वा इति परिशीलयति ओके इन्द्रकर्म इन्द्रस्य कर्म एषः करोति विष्णुः करोति इन्द्रकार्यमपि एषः करोति इति ओके इत्युक्ते प्रभुत्वम् इन्द्रस्य एकं गवर्नमेण्ट् अस्ति ओके सः एकं लीडर् अस्ति तत्कार्यमपि विष्णुः करोति इति महाकर्म आकाशवत् विस्तीर्णं ओके व्याप्तं कार्यं महत् कार्यम् एषः करोति महाकर्म ओके बहु कार्यं करोति इति वा
बृहत् कार्यं करोति वा इति अर्थः। ओके, महाकार्याणां कर्ता एषः इति अर्थः। कृतकर्म इत्युक्ते कार्यं कृतं कर्म। किं कृतं किं कर्म इत्युक्ते धर्मकार्याणि करोति। ओके, धर्मकार्याणि कृतवान्, सः स्वयं कृतवान् वा भक्तान् धर्मकार्यं कर्तुं प्रेरितवान् वा? कृतकर्म इति शब्दस्य अर्थः कर्म कृतवान्। किं कर्म कृतवान्? धर्मकर्म कृतवान्। कर्म इत्युक्ते कार्यम्। ओके, धर्मबद्धं कर्म कृतवान् इति अर्थः। धर्मकार्यं कृतवान् इति अर्थः। कृतागमः, एतदेव किञ्चित् वस्तुतः कृत आगमः। मान्ये कृत అంటే ఎగ్జాక్ట్ గా కృత ఇత్యుక్తే కిం మీనింగ్ అస్తి సంస్కృతే? कृतः इत्युक्ते कृतवान् इति अर्थः। అంతేనా? చేసిన చేసిన अभवत्, చేసిన, डन्, डन्, कृत इति। ओके, कृतागमः एतत् एकत्र एकस्मिन् पुराणे तस्य विवरणम् एवम् अस्ति। ब्रह्मदेवः, एतत् ब्रह्मविष्णुमहेश्वरब्रह्मण उपरि, ओके, एतस्य मूलब्रह्म यः अस्ति तस्य निःश्वासः यदस्ति, निट्टूर्पु इति तेलुगु भाषायाम् अस्ति। ओके, तत् तस्य निःश्वासात् वेदः आगतः इति। ओके, अतः अत्र कृत आगमः इति शब्दस्य वेदं त्यक्तवान्। ओके, वेदम् अत्र स्थापितवान् इति अर्थः। ओके, वेदस्य सृष्टिकर्ता ब्रह्मा इति। वस्तुतः वेदं कोऽपि लिखितवान् इति नास्ति कुत्रापि। ओके, अत्र वदन्ति अप्रयत्नेन वेदस्य आविष्करणम् अभवत् इति वदति। ब्रह्मदेवस्य निःश्वासात् वेदः आगतः इत्युक्ते अप्रयत्नेन आगतः। किम् आगतः? आगमः आगतः। आगमः इत्युक्ते वेदः। ओके, निगमः इत्युक्ते तत्र पुराण इतिहासात् आगमः निगमः इत्युक्ते। ओके, तदा कृत आगमः इत्युक्ते विशेषप्रयत्नं विना आगतः वेदः। ब्रह्मदेवः, ओके, तत्र आविष्कृतवान्। किम् आविष्कृतवान्? आगमम् आविष्कृतवान्। कथम् आगतम् इत्युक्ते विशेषप्रयत्नं विना। ओके, तस्य निःश्वासात् आगतम्। अप्रयत्नेन इति लिखितमस्ति अत्र। शङ्कराचार्यस्य वाक्यं पुनः एकवारं पठामि। धर्मात्मकं कर्म कृतवान् इति वा कृतः, वेदात्मकः आगमाय अनेन इति कृतागमः। अस्य महतः भूतस्य निःश्वसितम् एतत् ऋग्वेदः। एतत् वेदे अपि अस्ति इति वदन्ति। ओके, कृत आगमः। कृत आगमः इत्युक्ते निःश्रुत वेदः। निःश्रुत इत्युक्ते बहिरागतः वेदः। कस्मात् बहिः आगतः? ब्रह्मदेवस्य निःश्वासात् बहिः आगतः। ओके, तत् कृत आगमः अपि विष्णुः एव, विष्णुस्वरूपः एव इति। के वदन्ति एतं श्लोकम्? ఎక్కువ నో ప్రాబ్లం, భవతి చూస్ కరోతు। किमर्थं भवन्तः एव वदन्ति के सिद्धाः सन्ति? अरेन्द्र स किमपि न श्रुतवती इति अहं जानामि। किमपि वदति चेत् अन्यत् किमपि वदति।
अहं प्रयत्नं करोमि महोदय। अस्तु करोतु। शुभांगो लोकसारंगः सुतन्तुः तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। शुभांगः शुभ अव्ययानि यस्य अस्ति। लोकसारंगः लोकान् यः चालयति पालयति। सुतन्तुः विश्वं सर्वं सूत्रं सूत्रमाध्यमेन रक्षति, सूत्रद्वारा रक्षति। तन्तुवर्धनः तत् एतदेव एतत् सूत्रम् इति कथनेन वयं लोकम् इति यदि वदामः तर्हि तन्तु इति शब्दस्यापि लोकम् इत्येव स्वीकरोतु। ओके, तत्र लोकस्य वर्धनम् एषः करोति इति एव अर्थः। विवर्धयति, लयमपि वर्धनमपि सः करोति इति। सत्यम्। इन्द्रकर्मा इन्द्र इव लोकान् पालयति। महाकर्मा महान् कार्यान् करोति। कृतकर्मा डन् कार्याणि डन् इत्युक्ते यत् कार्याणि कृतं। कृतागमः वेदाः विना अप्रयत्नेन वेदाः आगतानि इति। वेदः आगतः, यदि तस्य यदि विवरणं कृतागमः इत्युक्ते अप्रयत्नेन बहिरागतः वेदः इत्येव अर्थः। तस्य यदि विशेषेण अर्थं ज्ञातुमिच्छन्ति चेत् ब्रह्मदेवस्य निःश्वासात् आगतः वेदः। विष्णुः तस्य वेदस्वरूपः एव विष्णुः, तद्वेदस्वरूपः एव विष्णुः इति। वेदस्वरूप विष्णुः अप्रयत्नेन आगतवान्। वस्तुतः अप्रयत्नेन आगतः वेदः एव, सः वेदः नान्यः विष्णुः एव। तत्र वेदे अपि किमस्ति, अप्रयत्नेन वेदः आगतः इति मीनिङ्ग्। कुतः? ब्रह्मदेवस्य निःश्वासात्। कस्य अप्रयत्नेन इत्युक्ते ब्रह्मदेवस्य। वस्तुतः अस्माकमपि उच्छ्वासनिःश्वासः भवति, प्रयत्नं विना एव भवति किल, तथा एव। तथा तस्य देवस्यापि तथा अप्रयत्नेन आगतात् निःश्वासात् वेदः कदाचित् बहिरागतः। ओके, सः वेदः अपि भगवत् स्वरूपः इति, तदेव विष्णुस्वरूपः इति। अस्तु, एतावता स्थगनीयं तर्हि स्थगयामि। इतोपि यदि श्लोकद्वयं भवति चेत् 800 नामानि समाप्तानि भवन्ति। वयं 980 नाम अस्ति कृतागमः इति। अस्य महतो भूतस्य निःश्वसितम् एतत् ऋग्वेदः। ఋగ్వేదాదులు బ్రహ్మదేవుని నుండి నిట్టూర్పు వాయువు వలె అప్రయత్నముగా ఆవిర్భవించినవి ఇది శృతిః వదతి। ఓకే, అతః కృత ఆగమః ఇది శబ్దస్య అర్థः अपि అప్రయత్నేన బహిరాగతः ఇది అర్థः। స్పష్టం వా? महाकर्मा विश्वकर्मा कृतकर्मा कर्तव्यम्। तावदेव। अन्यत् किमपि? अद्य पर्याप्तं वा?